दशमस्कन्धः अथैकचत्वारिंशोऽध्यायः 41st chapter रागं कुन्दलवराळी। श्रीशुक उवाच स्तुवतः तस्य भगवान् दर्शयित्वा जले वपुः भूयः समाहरत्कृष्टः नटो नाट्यमिव आत्मनः सोऽपि शान्तर्हितं वीक्ष्य जलादुन्मच्य सत्वरः कृत्वा च आवश्यकं सर्वं विस्मितः रथमागमत् तम् अपृच्छत् ऋषिकेशः किं ते दृष्टमिहाद्भुतम् भूमो व्यतितो एव तथा त्वां लक्षयामहे। अक्रूर उवाच अद्भुतानि यावन्ति भूमौ व्यतिवाजले त्वयि विश्वात्मकीतानि किं मे दृष्टं विपश्यतः यत्र अद्भुतानि सर्वाणि भूमौ व्यतिवाजले तं त्वानुपश्यतो ब्रह्मण् किं मे दृष्टमिगात्भुतम् इत्युक्त्वा चोदयामास स्यन्दनं गामिनी सुतः मथुरामनयद्रामं कृष्णं चैव दिनात्यये मार्गे ग्रामजना राजन् तत्र तत्र उपसङ्गताः वसुदेव सुतौ वीक्ष्य प्रीता दृष्टिं न चाददुः तावद्रजौकसः तत्र नन्दगोपालयो गृहः पुरोपवनमासाद्य प्रतीक्षन्तः अवतस्थिरे तान् समेत्याह भगवान् क्रूरं जगदीश्वरः गृहीत्वा पाणिना पाणिं प्रश्रितं प्रहसन्निव भवान् प्रश्यतामग्रे सहयानः पुरीं गृहम् वयं तु इहावमुच्याद रतो द्रक्ष्यामहे पुरीम्। अक्रूर उवाच नाहं भवत्यां रहितः प्रवेक्ष्ये मधुरां प्रभो त्यक्तुं नार्हसि मां नाथा भक्तं ते भक्तवत्सला आगच्छयामगेहान्नः सनागां कुर्वन्मोक्षज सहाग्रजः सगोपालैः सुहृद्भिश्च सुहृत्तम देहि पादरजसा गृहानो गृहनिधिनां यच्चौचेन अनुतृप्यन्ति पितरः साग्नयः सुराः अवनिज्याङ्घ्रियुगलं मासी श्लोक्यो बलिर्महाले ऐश्वर्यं मधुलं लेमे गतिक्षैकान्तिनां तु याम् आपहातेऽन्त्यवनजन्य स्त्रीलोकान् सुचयो पुनन् शिरसा दत्तया शल्वः स्वर्याता सकरात्मजाः देवदेवाय जगन्नाथा पुण्यश्रवण कीर्तना यदुत्तमोत्तम श्लोक नारायण नमोऽस्तु ते। श्री भगवान् उवाच आयास्ये भवतो गेहम् अहम् आर्य समन्वितः यदु चक्रद्रुहं हत्वा वितरिष्ये सुहृत्प्रियं। श्रीशुक उवाच एवमुक्तो भगवता सुपूर्वो विमनाय पुरीं प्रविष्टः कंसाय कर्मावेद्य कृतं ययो अतापराणे भगवान् कृष्णः सङ्कर्षणान्वितः मधुरा प्राविशद् गोपैः तितिक्षुः परिवारितः तदर्शतां स्फाटिकतुङ्गगोपुरद्वारा बृहद्धेमकपाटतोरणाम् ताम्रालघोष्टां परिकारुरासदाम् उद्यानरम्य उपवन उपशोभिताम् सौवर्णशृङ्गारकहन्यनिष्कुटैः श्रेणीसभाभिः भवनैरुपस्कृताम् वैडूर्यवज्रामलनीलविद्रुमैः मुक्ताहरिद्भिः वलभीषु वेदिषु दुष्टेषु जालामुकरन्द्रकुट्टिमेषु आविष्टपारावतवर्हिनादिताम् संसिक्तरत्यामनार्घचत्वरा प्रकीर्णमाल्याङ्कुरलाजतण्डुलाम् आपूर्णकुम्भैर्दधिचन्दनोक्षितैः प्रसूनदीपावलिभिः सपल्लवैः सवृन्दरम्बाकपुटैः सकेतुभिः स्वलङ्कृतद्वारगृहां सपट्टिकैः तां सम्प्रविष्टो वसुदेवनन्दनो वृतो वयस्यैः नरदेववर्त्मनाम् द्रष्टुं समीयुः त्वरिता पुरस्त्रियो वर्णानि चैवारुरुः नृपोत्सुकाः काश्चित् विपर्यत्रिदा वस्त्रभूषणा विस्मृत्य चैकं युगलेष्वतापराः कृतैकपत्रश्रवणीकरूपराणां त्वाद्बीयं तु अपराश्च लोचनम् अष्टन्त्येकाः ददवास्ति सोत्सवा अभ्युज्यमाना अकृतोपमज्जनाः स्वपत्ति उत्थाय निशम्य निस्वनं प्रपाययन्त्योर्भम् अपोह्य मातरः मनांसि तासामरविन्दलोचनः प्रगल्भलीलाहसितावलोकनैः चकारमत्तद्विरदेन्द्रविक्रमो दृशं तदक्षीरमणात्मनोत्सवम् दृष्ट्वा मुहुश्रुतमनुद्रुतचेतसस्तं तत्प्रेक्षण उत्स्फितसुदूक्षणलब्धमानाः आनन्दमूर्तिमुपगृह्य दृशात्मलब्धम् शिष्यत्वचो जहुः अनन्तमरिन्दमादिम् प्रासादशिखरारूढाः प्रीत्युत्फुल्लमुकाम्बुजाः अभ्यवर्षन् सौमनस्यैः प्रमदाबलकेशवो तद्यक्षतैः सोदपात्रैः स्रग्गन्धैरभ्युपायनैः तावानर्चुः प्रमुदिताः तत्र तत्र द्विजातयः ऊचुः पौराहो गोप्यः तपः किमचरन् महत्
या हेतो अनुपश्यन्ति नरलोकमहोत्सवो रजकं कच्चिदायान्तं रङ्गकारं गदागजः दृष्ट्वा यातवासांसि दौतानि यत्युत्तमानि च लेख्यावयो समुचितान्यङ्गवासांसि चागतो भविष्यति परं श्रेयः दादुस्तेनात्र संशयः स याचितो भगवता परिपूर्णेन सर्वदः साक्षेपं ऋषितप्राह मृत्योराज्ञस्वदुर्मदः विदुषान्येव वासांसि नित्यं गिरिवने चराः परिदत्त किमुत्तता राजद्रव्याणि अपीप्सत याताशु बालिशामेवं प्रार्थ्यं यदि जिजीविषा पद्मन्ति घ्नन्ति लुम्बन्ति दृप्तं राजकुलानि वै एवं कत्तमानस्य कपितो देवती सुतः रचकस्य कराग्रेण शिरः कायादपातयत् तस्यानुजीविनः सर्वे वासकोशान् विसृज्य वै दद्रुवुः सर्वतो मार्गं वासांसि च गृहेक्षितः वसित्वात्तप्रिये वस्त्रे कृष्णः सङ्कर्षणस्तदा शेषान्यादत्त गोपेभ्यः विस्मृत्य विसृज्य भुविकानिचित् तदस्तु वायकप्रीतः दयोर्वेषमकल्पयत् विचित्रवर्णैः शैलैः आकल्पैरनुरूपदः आलालक्षणवेषाभ्यां कृष्णरामो विरेजितुः स्वरं कृतौ बालगजौ पर्वणीव विकसिते तरौ तस्य प्रसन्नो भगवान् प्रादाचारूप्यमात्मनः श्रियं च परमां लोके बलैश्वर्यस्मृतीन्द्रियम् तदस्रुदानो भवनं स्मालाकारस्य जग्वधुः तौ दृष्ट्वा समुत्थाय ननाम शिरसा भुवि तयोः आसनमानीय पाद्यं च अर्घ्यार्हणादिभिः पूजां सानुगयोश्चक्रे स्रक्तामूलानुलेपनैः प्राहनः सार्थकं जन्म पावितं च कुलं प्रभो पितृदेवर्षयो मह्यं तुष्टा हि आगमनेन वाम् भवन्तु किल विश्वस्य जगतः कारणं परम् अवतीर्णा विहांशेन क्षेमाय च भवाय च न हि वामिषमादृष्टिः सुहृदोः जगदात्मनोः समयो सर्वभूतेषु उपजन्तं वदतोरपि तावाक्यावयतं कृत्यं किमहं करवाणि वा पुंसोऽत्यनुग्रहो येष भवद्भिः यन्नियुज्यते इत्यपि प्रेत्य राजेन्द्र सुतामा प्रीतमानसः शस्तैः सुगन्धैः कुसुमैः माला विरचिता ददौ ताविस्वलङ्कृतौ प्रीतौ कृष्णरामो सहानुगौ प्रणताय प्रपन्नाय दद्नुर्वरदौ वरान् सोऽपि वव्रेचला भक्तिं तस्मिन्नेव अखिलात्मनि तद्भक्तेषु सौहार्दं भूतेषु ददयां पराम् इति तस्मै वरं दत्त्वा श्रियं च अन्वयवर्धिने बलम् आयुः यशः कान्तिर्निर्जगाम सहाग्रजः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे पुरप्रवेशो नाम एकचत्वारिंशोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्द।